नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे योगविषयः एव वयं चर्चां कुर्मः। अत्र त्रिग्रहयोगचर्चामेव अहं करोमि। अत्र त्रिग्रहयोगे अत्र केन्द्रग्रहाः बुधः शुक्रः शनिश्च भवति। तेषां योगे जातः नरः कीदृशः भवति इति अनेन श्लोकेन कल्याणवर्मा विशदीकरोति। भवन्तः शृण्वन्तु। आदौ श्लोकः। मुखरो धूर्तोऽनृतवाक् परयुदिरदो भवेद् विषमशीलः बुध शुक्र सूर्यतनयैः कलास्वभिज्ञ स्वदेशरतः। अस्य श्लोकस्य व्याख्यानं च ईदृशरीत्या अहं करोमि। एतैः योगैः जातः नरः मुखरी भवति, सः शब्दायमानः भवति, सः वाचालः भवति, पुनः सः धूर्तः भवति। अत्र धूर्तः से विडः इत्यर्थः। पुनः सः अनृतवाक् भवति, न ऋतं वाक् यस्य सः अनृतवाक्, सः असत्यवादी भवति, सः सत्यवादी न, सः असत्यमेव सः वदति। पुनः सः जनः परयुवतिरथः भवति, सः परेषां युवतिषु रथः भवति, सः अन्यस्त्रीषु आसक्तः भवति, अस्य आसक्तिः भवति परेषां स्त्रीणां। पुनः सः विषमशीलः भवति, विषमं शीलं यस्य सः विषमशीलः, सः विषयप्रकृतिः भवति इत्यर्थः। पुनः सः कलासु अभिज्ञः भवति, सः कलासु अभिज्ञः, अभिज्ञानम् अस्य अस्ति इति अभिज्ञः, सः कलाविषयस्य मर्मं जानाति अयं जनः। कलाविषयेषु अस्य ज्ञानमस्ति, यद् ज्ञानं सः सम्यक् सः जानाति, अस्य प्रयोगं च सः करोति, प्रयोगविषयेपि सः समर्थः अस्ति। पुनः सः स्वदेशरथः भवति, सः स्वदेशे रथः अस्ति, स्वदेशे एव अस्य ताल्पर्यमस्ति, प्रवासशीलः अस्य न, स्वन्तं देशे एव स्थित्वा तत्रैव तस्य कलाभिज्ञानं, स्त्रीविषयं, विषमशीलत्वं सः प्रकटन्नेव वर्तते इत्यर्थः। धन्यवादः।